आर्यपर्यन्तां वन्दे गुरुपरम्पराम् हैमोर्ध्वपुण्ड्रमजहं मकुटं सुनासं मन्दस्मितं मकरकुण्डलचारुगण्डं बिम्बाधरं बहुलदीर्घकृपाकटाक्षं श्रीवेङ्कटेशमजमात्मनिभावयेऽहम् निरुपमगुणसिन्धुर्नित्यलक्ष्मीसमेतो निखिलनिगमवेद्यो निस्तुलो वेङ्कटेशः निजचरणसमर्चासक्तभक्तौगलक्षी निवहतु हृदये मे स्वां विभक्तिं विदन्वन् अभयवरदहस्तां पद्मसिंहासनस्तां कनककमलयुग्मां प्रोल्लसत्पाणि पद्माम् अपरिमिततनुमध्यां कुम्भिकुम्भस्तनाढ्यां मृदुलजगनशोभां राज्यलक्ष्मीं नमामि। वामे भूमिसुता पुरस्तु हनुमान् पश्चात् सुमित्राहुतः शत्रुघ्नो भरतश्च पार्श्वफलयो वायुज्यादिकोणेष्वपि सुग्रीवश्च विभीषणश्च यवराट् तारास्तौ जाम्भवान् मध्ये नीलसरोजकोमलरचिन्तामं भजे श्यामलम्। ॐ एकाक्षरं त्वक्षरिता हि सोमे हिरण्य जातीः मृडीन एकः त्वं विश्वभूर्भूतपतिः पुराणः पर्जन्यएको भुवनस्य गोप्ता विश्वे निमग्नः पदवीकवीनान् पञ्जातवेदा भुवनस्य नादः अजस्त्वमग्रे स हिरण्यरेता यज्ञस्त्वमेवैकविभुः पुराणः प्राणः प्रसूतर्भुवनस्य यो निर्व्याप्तं त्वजायेकपदेन विश्वं त्वं विश्वभूर्यो निरपागं सुगर्भः कुमार एकोऽपि शिखः सुधन्वा वितत्य बाणं तरुणार्कवर्णं व्योमान्तरे रश्मिमजगुं सुनाभिः तदर्ववेत्ता भुवनस्य गोप्ता नाभिर्जनानां जिरिता प्रजानां प्रोतास्य होता विजितिः क्रतूनां प्रजापतिश्चन्दमयो निगर्भः सामैश्च साङ्गं विरजस्कवाहकं हिरण्मयं वेदविदां वरिष्ठम् यमद्वरे ब्रह्मविदस्तुवन्ति सामैर्यजर्भिः कृतविस्त्वमेव त्वग्स्त्रीमागस्त्वं च कुमार एकस्त्वगुम्भिकुमार्यण्डभूतस्त्वमेव त्वमेव धाता वरुणश्च राजा त्वं वत्सरोऽग्निर्यम एव शर्वः मित्रस्तु पर्णश्चन्द्र इन्द्रोदरुद्रस्पष्टा विष्णुस्तविता गोपतिस्त्वं त्वं विष्णुर्भूतानि तत्राहुदैत्यस्त्वजावृतं जगदुल्बेन गर्भः त्वं भूर्भुवस्त्वगुह्यतेस्तु सोनस्त्वगं हिस्पजम्भूरित विश्वतोमुखः य एवं नित्यं वेदयते गुहाशयं प्रभुं पुराणकं सर्वभूतकं हिरण्मयं बुद्धिमतां पराङ्गतिगं स बुद्धिमान् बुद्धिमतीक्षतिष्ठति। ॐ आत्माहार्षमन्तरबोध्रवस्तिष्ठा विचाचलिः विशस्वा सर्वा वाञ्छन् त्वस्मिन् राष्ट्रमधिश्रय इहैवैरिमाव्यदिष्टाः पर्वत इवाविचाचलिः इन्द्र इवेह ध्रुवस्थिष्ठेह राष्ट्रमुदारय इन्द्र एनमदीधर ध्रुवं ध्रुवेण